भारतस्य संविधानम् उद्देशिका वयम् भारतस्य जनाः भारतम् सम्पूर्ण प्रभुत्व सम्पन्नम् समाजवादिनम् समुदायनिरपेक्षम् लोकतन्त्रात्मकम् गणराज्यम् भवतु तस्य समस्तान् नागरिकाश्च सामाजिकम् आर्थिकम् राजनीतिकम् च न्यायम् विचारस्य अभिव्यक्तेः आस्थायाः धर्मस्य उपासनायाश्च स्वतन्त्रताम् प्रतिष्ठायाः अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः अखण्डतायाश्च सुनिश्चायकां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पा अस्यां स्मृतियां संविधानसभायाम् अद्य क्रिस्तीय नवचत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतिः तमे दिनाङ्के षड् अधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मार्पितं च कुर्महे। धन्यवादः।